शिवे नारायणी नमस्तुते श्रीरूपेण उग्रेण हन्तु दैत्यान् शिवोद्यमे त्रैलोक्यदानसहिते नारायणी नमस्तुते महावदने सहस्रनयनोज्ज्वले प्राणहरे चैत्रे नारायणी नमस्तुते शिवदोषेश्वरूपेण हन्तु दैत्य महाबले घोररूपे महारावे नारायणी नमस्तुते करालवदने शिरोमाला विभूषणे चामुण्डे मुण्डवदने नारायणी नमस्तुते लक्ष्मी लज्जे महाविद्ये सत्ये पुष्पेश्वरैश्रुवे महारात्रि महाविद्ये नारायणी नमस्तुते एते सरस्वती वरे भूतिवा प्रवितामते यजे तं प्रसीदेशे नारायणी नमस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ते समन्विते वयवेत्रायिनो देवि दुर्गे देवि नमस्तुते तन्मे वदनं सौम्यं लोचनत्रय भूषिता पातुन सर्वभीतेभ्य कात्यायनी नमस्तुते बालाकडालमत्युग्रामते शासुरसूदना भद्रकाली नमस्तुते जगातु नो देवी देवी महासुराणा मूर्ते कृत्वाम्बिके तर्कसौधिकान्यासु विवेकदीपेष्वर्गेषु वर्गेषु सकात्मनन्याम् यत्रोपविशाचनाकायत्रालयो दशुबलानि यत्रो यत्रे त्वं परिपाति विश्वाम् विश्वेश्वरि त्वं परिपाति विश्वं विश्वासिकाधारयति च विश्वाम् विश्वेशवन्द्या भवते भवन्ति विश्वासयायै प्रसीद परिपालय नोरिभिजय नित्यं यथा दुरवधारतु नैव सत्या सर्वजगतां प्रथमं दयातु उत्पादपाकजन्तां प्रसीदत्वं देवि विश्वासि हरिणी लोक्यवासिनामित्ये लोकानां वरदा भवाच वरदाहं दुर्गणावरं यन्मदच्छामि एवमेव त्वया कार्यमस्मद्वैरेविलासनम् वैवत्रैतन्तरे प्राप्तयत्ताविंशतिर्वेयुगे शुम्भसेवान्यामुपद्यते मातुरो गोपग्रहे जाता यशोदा गर्भदं भवान् नाशयिष्यामि विञ्जाचलनिवासिने पुनरप्यति रौद्रेण रूपेण पृथवीतले अवधिर्यादिष्यामि वैश्वजिष्टान्तमानुग्रहान् वैश्वजिष्टान् महासुरान्ति कुसुमोपमान् देवतान् स्वर्गे मर्जलोके यमानवान्ति सुतरां रक्षसन्ति चतुर्वार्षिक्यमनावृष्टा मनं पदे मुनिभिर्सन्तावो सम्भविष्यामि आकाशतेन नेत्राणां निरीक्षिष्यामिखिलं लोकमात्मदे समत्वये करिष्यामि शाकं परेषु विख्यातं सदायाभ्यमहम्भवे तत्रैव भविष्यामि चतुर्भाग्यं मातुरां देवीषु विख्यातं तत्रैनावरिष्यते पुरश्चाहं यदा भीमं रूपं कृत्वा हिमाचले श्रीपत्रेष्यामि मुनिनां मूर्तया देवीति विख्यातं तन्मे नाम भविष्यते महाबाधां करिष्यते तदाहं ब्राह्मणं रूपं कृत्वा सङ्खय तत्पदा त्रैलोक्यस्य हितार्थाय हाल तारा बेलिया तू मारा राजड़ा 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 तारा दुख भागू
अणखो करे मारा राजड़ा, अजड़ी अणखो करे मारा राजड़ा, मजड़ी अणखो करे मारा राजड़ा। सरितो मार्गवाहिन्या तथा संतत्पादिते स्वाहा। ततो देव गणा सर्वे हर्ष निर्भर मानसा बहुता निर्दय तस्मिन् गन्धर्वाललितं जगो स्वाहा। दीक्षानिताश्वनाय स्वाहा। गिरितं जी भरी राखजो, माताजी नो ध्यान धरी जाजो। भगवती देवी नमो वंदे जय पाप विनाशिनी बहुफलदे जय सोमन सोम कपाल करे प्राण मामि तुदे विनारे स्वा बालर वेद्यो देवे नगरीदा तो सर्वतो भद्रमंडल देवता तथा च पूजित देवता आवाज देवता स्थापित देवता नाम एक मंत्र है उत्तर भोजनम जगरेशे मृतमे देवता नाम आवाज देवता नाम स्थापित देवता नाम उत्तर भुजना धे केवला नमस्कार नमस्कारो मी नमः प्रार्थना।
अनेन पूजन कृतेन कर्मादेष्ट देवता प्रियदान नमः पधराई जाओ मनोज भाई पाछी जलनी चमची भरी राखजो अग्ने अग्ने नमः दक्षिणे यमाय नमः नैऋत्ये नैऋत्याय नमः पश्चिमे वरुणाय नमः वायव्ये वायुं नमः उत्तरे कुबेराय नमः ईशाने ईश्वराय नमः देवोताले बले रहे नमः बलिदानेन चतुर्दश दिक्पाल देवता प्रियदान नमः बधा पुरुषो डाबा भगनी पेनी जमीन उपर तण वखत पछाड़ो ऋण नो नाश थजो रोग नो नाश थजो शत्रु नो पराजय होजो चालो हवे चा पानी पीवानो इंटरवल छे હોમી દેવાનું છે ને હહોના કુળદેવી માતાજી નું સ્મરણ કરીને ચાલો શ્રીફળ લઈને બધા ઉભા થઈ જાઓ હહોના સ્થાને विश्वं भवे अखिल विश्वतणे जनेता विद्याधरे वदन मावस जो विधाता दुर्बुद्धि ने दुर करे सद्बुद्धि आपो मां पाहियो भगवते भव दुख कापो मां पाहियो भगवते भव दुख कापो भूलो पड़े भवरणे भटको भवाने सूजे नहीं लगिर कोई दिशा जवाने बासे भयंकर वणे मन नाव तापो मां पाहियो भगवते भव दुख कापो मां पाहियो भगवते भव दुख कापो आरंक ने उगरवान थी कोई आरो જન્માદ છું જનની હું ગહી બાહી તારો નાસુ સુણો ભગવતે શિશુ નાવિલાપો માં પાહ્યો ભગવતે ભવ દુઃખ કાપો માં પાહ્યો ભગવતે ભવ દુઃખ કાપો કર્મ જન્મ કથની કહેતા વિચારું આ સૃષ્ટિમાં તુજ વિના નથી કોઈ મારું કોને કહું કઠણ યોગ તણો બળાપો માં પાહ્યો ભગવતે ભવ દુઃખ કાપો હું કામ ક્રોધ મદ મોહ થકી છકેલો આડંબરે અતિ ઘણો મદથી બકેલો દોષો થકે દૂષિત ના કરી માફ પાપો માં પાહ્યો ભગવતે ભવ દુઃખ કાપો માં પાહ્યો ભગવતે ભવ દુઃખ કાપો ન
શાસ્ત્ર ના શ્રવણ નો પય પાન કે ધો હા મંત્ર કે સ્તુતિ કથા નથી કાય કે ધો શ્રદ્ધા ધરે નથી કરાતવ નામ જાપો માં પાહિયો ભગવતે ભવ દુખ કાપો માં પાહિયો ભગવતે ભવ દુખ કાપો રે રે ભવાની બહુ ભૂલ થઈ જ મારે આ જિંદગી થઈ મને અતિશય કારે તો શોક જાળીશ ઘડા તવ છાયાપો માં પાહિયો ભગવતે ભવ દુખ કાપો માં પાહિયો ભગવતે ભવ દુખ કાપો ખાલી ન કોઈ સ્થળ છે વિનયાપ ધારો બ્રહ્માંડ માયણુ યણુ મહિવાસ તારો શક્તિ ન માપ ગણવાય ગણિત માપો માં પાહિયો ભગવતે ભવ દુખ કાપો માં પાહિયો ભગવતે ભવ દુખ કાપો પાપે પ્રપંચ કરવા બધી વાત પૂરો ખોટો ખરો ભગવત